अमृत बिंदु उपनिषद हरे ओ सहनाववतु सहनौ भुनक्तु सहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 हरे ॐ मनो हि द्विविधं प्रोक्तं शुद्धं चाशुद्धमेव च अशुद्धं कामसंकल्पं शुद्धं कामविवर्जितं मन एव मनुष्याणां कारणं बन्धमोक्षयोः बन्धाय विषयासक्तं मुक्त्यै निर्विषयं स्मृतं यतो निर्विषयस्यास्य मनसो मुक्तिरिष्यते अतो निर्विषयं नित्यं मनः कार्यं मुमुक्षुणा निरस्तविषयासङ्गं संनिरुद्धं मनो हृदि यदा यात्यात्मनो भावं तदा तत्परमं पदं तावदेव निरोद्धव्यं यावत् हृदि गतं क्षयम् एतद् ज्ञानं च ध्यानं च शेषो न्यायश्च विस्तरः नैव चिन्त्यं न चाचिन्त्यं न चिन्त्यं चिन्त्यमेव तत् पक्षपातविनिर्मुक्तं ब्रह्म सम्पद्यते तदा स्वरेण सन्धयेद्योगम् अस्वरं भावयेत् परम् अस्वरेणानुभावेन न भावो भाव इष्यते तदेव निष्कळं ब्रह्म निर्विकल्पं निरञ्जनं तद्ब्रह्माहमिति ज्ञात्वा ब्रह्म सम्पद्यते ध्रुवं निर्विकल्पमनन्तं च हेतुदृष्टान्तवर्जितम् अप्रमेयमनादिं च यज्ञात्वा मुच्यते बुधः न निरोधो न चोत्पत्तिः न बद्धो न च साधकः न मुमुक्षुर्न वै मुक्तः इत्येषा परमार्थता एक एवात्मा मन्तव्यः जाग्रत्स्वप्नसुषुप्तिषु स्थानत्रयव्यतीतस्य पुनर्जन्म न विद्यते एक एव हि भूतात्मा भूते भूते व्यवस्थितः एकधा बहुधा चैव दृश्यते जलचन्द्रवत् घटसंवृतमाकाशं नीयमाने घटे यथा घटो नीयेतनाकाशः तद्वज्जीवो नभोपमः घटवद्विविधाकारं भिद्यमानं पुनः पुनः तद्भेदे च न जानाति न जानाति च नित्यशः शब्दमायावृतो नैव तमसो याति पुष्करे भिन्ने तमसि चैकत्वम् एक एवानुपश्यति शब्दाक्षरं परं ब्रह्म तस्मिन् क्षीणे यदक्षरं
तद्विद्वानक्षरं ध्यायेत् यदिच्छेच्छान्तिमात्मनः। द्वे विद्ये वेदितव्ये तु शब्दब्रह्म परं च यतु शब्दब्रह्मणि निष्णातः परं ब्रह्माधिगच्छति। ग्रन्थमभ्यस्य मेधावी ज्ञानविज्ञानतत्परः पलालमिव धान्यार्थी त्यजेद्ग्रन्थमशेषतः गवामनेकवर्णानां क्षीरस्याप्येकवर्णता क्षीरवत्पश्यते ज्ञानम् लिङ्गिनस्तु गवां यथा घृतमिव पयसि निगूढम् भूते भूते च वसति विज्ञानम् सततं मनसि मधयितव्यम् मनोमन्धानुभूतेन ज्ञाननेत्रं समाधाय चोद्धरेद्वह्निवत्परम् निष्कलं निश्चलं शान्तं तद्ब्रह्माहमिति स्मृतं सर्वभूताधिवासं च यद्भूतेषु वसत्यपि सर्वानुग्राहकत्वेन तदस्म्यहं वासुदेवः तदस्म्यहं वासुदेवः इत्युपनिषतु। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः हरेः ॐ तत्सत्।